इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी बिहार राज्ये मुख्यमंत्री महिला वृत्ति योजनायाः शुभारम्भम् अकरोत्। सहैव प्रोक्तवान् यत् महिला केन्द्रित योजनाभ्यः सर्वेऽपि वर्गाः लाभान्विताः सञ्जाताः। भारतीय वायुसेनया षड्दशकेभ्यः अपि अधिकं कालं यावत् राष्ट्रं सेव्यमानाय प्रख्यात युद्धविमानाय मिग-21 इत्यस्मै अद्य सम्मानपूर्वकम् अन्त्यप्रस्थानम् आविष्कृतम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मु अद्य नवदिल्लीस्थे राष्ट्रपति भवने प्रतिष्ठित राष्ट्रिय भूविज्ञान पुरस्कारं प्रदत्तवती। संयुक्तराज्य अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः प्रोक्तवान् यत् सः इस्राएल देशस्य पश्चिम तटोपरि अधिकारः नैव अङ्गीकरिष्यति। अपि च पुरुषाणां 20x20 एशिया चषक प्रतिस्पर्धा दुबईनगरे भारत श्रीलंकादेशयोः मध्ये सुपर 4 इत्यस्यान्तर्गतं भविष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रोक्तवान् यत् प्रशासनेन महिला केन्द्रिताः बह्व्यः योजनाः कार्यक्रमाश्च प्रचालिताः। एतैः कार्यक्रमैः समाजस्य सर्वेऽपि वर्गाः लाभान्विताः सञ्जाताः। बिहार राज्ये मुख्यमंत्री महिला रोजगार योजनायाः शुभारम्भावसरे नवदिल्लीतः दृश्यांकन माध्यमेन भाषमाणः श्रीमोदी अवदत् यत् केन्द्रसर्वकारः तथैव बिहारस्य मुख्यमन्त्रिणः नीतीश कुमारस्य सर्वकारश्च एकीभूय महिला कल्याणार्थं कार्यरतौ स्तः। आयुष्मान भारत योजना से किया बिहार की लाखों महिलाओं को 5 लाख रुपए तक का मुफ्त इलाज मिल रहा है। गर्भवती महिलाओं के लिए जो मातृ वंदना योजना चल रही है उसमें भी माताओं के खाते में सीधे पैसे जा रहे हैं ताकि उस समय वो अच्छा पोषण ले सके और प्रसूता में कोई संकट न आ जाए, माँ या बच्ची की जिंदगी बच जाए। प्रधानमन्त्रिणा समुद्घोषितं यत् अस्याः योजनायाः अन्तर्गतं 75 लक्षाधिकाः महिलाः स्वबैंक कोषेषु साक्षात् 10,000 रूप्यकाणां लाभम् अवाप्नुवन्। तेनोदीरितं यत् अस्याः योजनायाः आधारः 11 वर्षेभ्यः पूर्वं प्रधानमन्त्री जनधन योजना माध्यमेन प्रतिष्ठापितः। सः सबलं प्रोक्तवान् यत् भ्रष्टाचारं विना साहाय्य राशिः साक्षात् महिलानां बैंक कोषेषु प्रेष्यते। मुख्यमंत्री महिला रोजगार योजनां नवरात्रस्य उपहारत्वेन प्रतिपादयता प्रधानमन्त्रिणा विश्वासः प्रकटितः यत् द्विशक्ति शासनस्य प्रयासेन बिहारे लखपति स्वसृणाम् अधिकतमा संख्या भविष्यति। केंद्र सरकार ने देश में 3 करोड़ लखपति दीदी बनाने का लक्ष्य रखा है। 2 करोड़ से अधिक बहनें अब तक लखपति दीदी बन चुकी हैं और मैं गांव की महिलाओं की बात कर रहा हूं। उनकी मेहनत से गांव बदले हैं, समाज बदला है और परिवार का रुतबा भी बदला है। प्रधानमन्त्रिणा प्रोक्तं यत् केन्द्र सर्वकारः 3 कोटि महिला उद्यमिनां निर्माणार्थं कृतसंकल्पो वर्तते। अत्रावधेयं यत् एतासु 2 कोट्यधिकाः महिलाः अस्मिन् क्षेत्रे निर्मिताः येन समाजे परिवारे च बृहद् परिवर्तनं समुत्पन्नम्। श्रीमोदिना विज्ञापितं यत् मुद्रा, ड्रोन दीदी, बीमा सखी, बैंक सखी इत्येताः योजनाः उद्यमावसराणां विस्तारं कुर्वन्ति। जनधन योजनान्तर्गतं 30 कोट्यधिकानां महिलानां बैंक कोषाः उद्घाटिताः। सहैव एते कोषाः आधार संख्यया दूरवाणी संख्यया च संलग्नाः सन्ति। 6 दशकेभ्यः अपि अधिकं कालं यावत् राष्ट्रं सेव्यमानाय भारतीय वायुसेनायाः प्रख्यात युद्धविमानाय मिग-21 इत्यस्मै अद्य सम्मानपूर्वकम् अन्त्यप्रस्थानम् आविष्कृतम्। चण्डीगढ़ विमानपत्तने सम्पन्ने अस्मिन् प्रस्थानिक समारोहे रक्षामन्त्री राजनाथ सिंहः, चीफ ऑफ डिफेंस स्टाफ जनरल अनिल चौहानः,
वायुसेनायाः प्रमुखः एयर मार्शल एपी सिंहः अन्ये च गणमान्यजनाः उपस्थिताः आसन्। मिग-21 इत्यस्य विमानस्य सञ्चालनम् औपचारिक प्रदर्शनेन सह सम्पन्नः। अत्रावसरे श्रीसिंहेन प्रोक्तं यत् 1991तमे वर्षे भारत पाकिस्तान युद्धे मिग-21 इत्यस्य अपूर्व योगदानम् आसीत्। तेन प्रोक्तं यत् एतादृशाः अनेके अवसराः आगताः यदा मिग-21 इत्यनेन स्वस्य निर्णायक क्षमतायाः प्रदर्शनं कृतम्। तेन प्रोक्तं यत् मिग-21 इति राष्ट्रिय गौरवमस्ति, तस्य सर्वातिश्रेष्ठा विशेषता तस्य बहुमुखी प्रतिभा वर्तते। मिग-21 अनेक वीरतापूर्ण कृत्यों का साक्षी रहा है। 1971 के वार से लेकर कारगिल के युद्ध तक या फिर बालाकोट एयर स्ट्राइक से लेकर ऑपरेशन सिंदूर तक ऐसा कोई क्षण नहीं रहा जब मिग-21 ने हमारी आर्म्ड फोर्सेस को जबरदस्त मजबूती न प्रदान की हो। हर बार मिग-21 ने तिरंगे का सम्मान बढ़ाया है। सः प्रोक्तवान् यत् स्वस्य दीर्घकालिक जीवने विमानेन बहवः कार्यभाराः निर्व्यूढाः। चीन भारतस्य युद्धस्य अनन्तरं 63-90तमे वर्षे भारतीय वायुसेनायाम् एतत् विमानं सम्मिलितं मिग-21 इति देशस्य प्रथमं सुपरसोनिक युद्धविमानम् आसीत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य नवदिल्लीस्थे राष्ट्रपति भवनस्य सांस्कृतिक केन्द्रे 24,200तमवर्षस्य प्रतिष्ठित राष्ट्रिय भूविज्ञान पुरस्कारं प्रदत्तवती। राष्ट्रिय भूविज्ञान पुरस्कारः भूविज्ञानस्य क्षेत्रे देशस्य पुरातनेषु प्रतिष्ठित सम्मानेषु च अन्यतमः वर्तते। पुरस्कार विजेतृभ्यः शुभकामनां प्रयच्छन्त्या राष्ट्रपतिना प्रोक्तं यत् एषः पुरस्कारः भूविज्ञानस्य क्षेत्रे तेषां प्रतिबद्धतां, नवाचारम्, उत्कृष्टतां च सम्मानयितुं प्रदीयते। तया एतदपि प्रकाशितं यत् खनिजैः मानवसभ्यतायाः विकासे महत्वपूर्णं योगदानं प्रदत्तं, सहैव उद्योगेषु आधारशिलापि संस्थापिता। राष्ट्रपतिः प्रोक्तवती यत् कृष्णाङ्गारकेण सहैव लौहधातुना विना औद्योगिकीकरणस्य कल्पनापि दुस्साध्या वर्तते। प्रधानमन्त्रिणा नरेन्द्रमोदिना पूर्वप्रधानमन्त्रिणे डॉ मनमोहन सिंहाय तस्य जयन्त्यवसरे श्रद्धाञ्जलिः समर्पितः। एकस्मिन् सामाजिक सञ्जालीय सन्देशे श्रीमोदिना राष्ट्रनिर्माणे तस्य योगदानं स्मृतम् इति। संयुक्तराज्य अमेरिकायाः राष्ट्रपति डोनाल्ड ट्रम्पः प्रोक्तवान् यत् सः इस्राएल देशस्य पश्चिमतटोपरि अधिकारः नैव अङ्गीकरिष्यति। श्री ट्रम्प इत्यनेन इयं टिप्पणी गतदिने वार्ताहरैः सह वार्तालापावसरे कृता। इतः पूर्वम् इस्राएल प्रधानमन्त्री बेंजामिन नेतन्याहुः अद्य न्यूयॉर्क नगरे संयुक्तराष्ट्रमहासभायाः सम्बोधनार्थम् अमेरिकां सम्प्राप्तवान्। संयुक्तराष्ट्रमहासभा शिखर सम्मेलनानन्तरं यदा अनेकैः देशैः फिलिस्तीन देशाय औपचारिकरूपेण मान्यता प्रदत्ता तदा अवसादः संवर्धितः। ट्रम्पस्य टिप्पण्या इस्राएल सर्वकारः स्तब्धो जातः। पुरुषाणां 20x20 एशिया चषक प्रतिस्पर्धा दुबई नगरे भारत श्रीलंका देशयोः मध्ये अन्तिम सुपर 4 इत्यस्यान्तर्गतं भविष्यति। स्पर्धेयम् अद्य रात्रौ 8 समारप्स्यते। भारतेन पूर्वमेव निर्णायक चरणाय स्थानं सुनिश्चितमस्ति। अपरत्र श्रीलंकादलं प्रतिस्पर्धातः बहिर्भूतः। एकवारं पुनः मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी बिहार राज्ये मुख्यमन्त्री महिला वृत्ति योजनायाः शुभारम्भम् अकरोत्। सहैव प्रोक्तवान् यत् महिला केन्द्रित योजनाभ्यः सर्वेऽपि वर्गाः लाभान्विताः सञ्जाताः। भारतीय वायुसेनया 6 दशकेभ्यः अपि अधिकं कालं यावत् राष्ट्रं सेव्यमानाय प्रख्यात युद्धविमानाय मिग-21 इत्यस्मै अद्य सम्मानपूर्वकम् अन्त्यप्रस्थानम् आविष्कृतम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्लीस्थे राष्ट्रपति भवने प्रतिष्ठित राष्ट्रिय भूविज्ञान पुरस्कारं प्रदत्तवती इति वार्ताः।